ब्राह्मे मुहूर्ते चोद्धाय चिन्तयेदात्मनो हितं स्मरणं वासुदेवस्य कुर्यात् कलिमलापहं श्रीमद्रामाभिधानं विधुतकलिमलं ब्रह्मधर्मस्य मूलं स्मृत्वा ब्राह्मे मुहूर्ते सकलसुकृतिभिः सम्प्रबद्धैरुपास्यं स्मृत्वा मन्वत्रिमुख्यानपि निखिलमुनीन् धर्मधामप्रदीपान् विश्वादर्शं विधास्ये विमलमतिकृते धर्मशास्त्रस्य सारं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। धर्मप्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं सुखमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। कृष्णत्वदीयपदपङ्कजपञ्जरां तम् अद्यैव मे विशतु मानसराजहंसः प्राणप्रयाणसमये कफवातपित्तैः कण्ठावरोधनविधौ स्मरणं कुतस्ते। कृष्ण कृष्णेति कृष्णेति यो मां स्मरति नित्यशः जलात् सूर्यो यथा पद्मं नरकादुद्धराम्यहं सकृन्नारायणेत्युक्त्वा पुमान् कल्पशतत्रयं गङ्गादिसर्वतीर्थेषु स्नातो भवति पुत्रका सकृदुच्चरितं येन हरिरित्यक्षरद्वयं बद्धपरिकरस्तेन मोक्षाय गमनं प्रति ध्यायेदादित्यसङ्काशं वासुदेवं चतुर्भुजं शङ्खचक्रगदापद्मवनमाला विराजितं तत्पादोदकजां धारां निपतन्तीं स्वमूर्धनि चिन्तयेद्ब्रह्मरन्ध्रेण प्रविशन्तीं स्वकान्तनुं तया संक्षालितं सर्वमन्तर्देहगतं मलं महर्षिर्भगवान् व्यासः कृत्वेमां संहितां पुरा श्लोकैश्चतुर्भिर्धर्मात्मा पुत्रमध्यापयत्सुखं मातापितृसहस्राणि पुत्रदारशतानि च संसारेष्वनुभूतानि यान्ति यास्यन्ति चापरे हर्षस्थानसहस्राणि भयस्थानशतानि च दिवसे दिवसे मूढ मा विशन्ति न पण्डितम् ऊर्ध्वबाहुर्विरौम्येष न च कश्चित् शृणोति मे धर्मादर्थश्च कामश्च स किमर्थं न सेव्यते न जातु कामान्न भयान्न लोभाद्धर्मं च चेत् जीवितस्यापि हेतोः धर्मो नित्यः सुखदुःखे त्वनित्ये जीवो नित्यो हेतुरस्य तु अनित्यः इमां भारतसावित्रीं प्रातरुद्धाय यः पठेत् स भारतफलं प्राप्य परं ब्रह्माधिगच्छति दधिमधुरं मधुमधुरं द्राक्षा मधुरासितापि मधुरैव मधुरादपि मधुरतरं मधुरानाथस्य नाम यद्गीतं मृद्वीकारसितासिता समसिता स्फीतं निपीतं पयः स्वर्वातेन सुधाव्यधायि कतिधारम्भाधरखण्डितः सत्यं ब्रूहि मदीयजीव भवता भूयो भवे भ्राम्यता कृष्णेत्यक्षरयोरयं मधुरिमोद्गारः क्वचिल्लक्षितः हे जिह्वे रससारज्ञे सर्वदा मधुरप्रिये नारायणाख्यं पीयूषं पिब जिह्वे निरन्तरं जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरं पाणिद्वन्द्व समर्चयाच्युतकथा श्रोत्रद्वयत्वं शृणु
कृष्णं लोकयलोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयं जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमाधोक्षजम् योगोशतं कनकशृङ्गमयं ददाति विप्राय वेदविदुषे च बहुश्रुताय पुण्यां च भारतकथां शृणुयाच्च नित्यं तुल्यं फलं भवति तस्य चैव प्रातस्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोधतनुर्युजूंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्त्यरूपं प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरैर्नृतमर्चितं च वृष्टिप्रमोचनविनिग्रहहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च त्वं सर्वलोककलनात्मककालमूर्तिं संसारबन्धनविमोचनमादिदेवम् श्लोकत्रयमिदं भानोः प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात् प्रातस्मरामि गणनाथमनाथबन्धुं सिन्धूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकबृन्दवन्द्यं प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानं तं तुन्दिलं द्विरसनप्रिययज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः कुमारं प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकाननविनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं लोकत्रयविभूषणं प्रातरुद्धाय सततं यः पठेत् प्रयतः पुमान् स सर्वभोगानाप्नोति गणाधिपपदं ततः प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभां सद्रत्नवत्सकलकुण्डलहारशोभां दिव्यायुधोर्जितसुनीलसहस्रहस्तां रक्तोत्पलाभचरणां मनसा परेशां प्रातर्नमामि महिषासुरचण्डमुण्डशुम्भासुरप्रमुखदैश्च विनाशदक्षां ब्रह्मेन्द्ररुद्रमुनिमोहनशीलशीलां चण्डीं समस्तसुरमूर्तिमनेकरूपां प्रातर्भजामि भजतामखिलार्थदात्रीं धात्रीं समस्तजगतां दुरितापहन्त्रीं संसारबन्धनविमोचनहेतुभूतां मायां परां मुनिभिरन्तरुपास्यमानां श्लोकत्रयमिदं देव्याश्चण्डिकायाः पठेन्नरः सर्वान् कामानवाप्येह देवी लोके महीयते प्रातस्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषभवाहनमम्बिकेशं खट्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरणौषधमद्वितीयं प्रातर्नमामि गिरिशं गिरिजार्थदेहं सर्गस्थितिप्रणयकारणमादिदेवं विश्वेश्वरं विजितविश्वमनोभिरामं संसाररोगहरणौषधमद्वितीयं प्रातर्भजामि शिवमेकमनन्तमाद्यं वेदान्तवेद्यमनघं पुरुषं महान्तं नामादिभेदरहितं च षड्भावशून्यं संसाररोगहरणौषधमद्वितीयं प्रातः समुद्धाय शिवं विचिन्त्य श्लोकत्रयं येनुदिनं पठन्ति ते दुःखजातं बहुजन्मसञ्चितं हित्वा पदं यान्ति तदेव शम्भोः प्रातस्मरामि भवभीतिमहार्तिशान्त्यै नारायणं गरुडवाहनमब्जनाभं ग्राहाभिभूतवरवारणमुक्तिहेतुं
चक्रायुधं तरुणवारिजपत्रनेत्रं प्रातर्नमामि मनसा वचसा च मूर्ध्ना पादारविन्दयुगलं परमस्य पुंसः नारायणस्य नरकार्णवतारणस्य पारायणप्रवणविप्रपरायणस्य प्रातर्भजामि भजतामभयङ्करं तं प्राक्सर्वजन्मकृतपापभयापहृत्यै योग्राहवक्त्रपतिताङ्घ्रि गजेन्द्रघोरशोकप्रणाशम् अकरोद्धृतशङ्खचक्रः श्लोकत्रयमिदं पुण्यं प्रातःकाले पठेत्तु यः लोकत्रयगुरुस्तस्मै दद्यादात्मपदं हरिः ब्रह्मा मुरारिस्त्रिपुरान्तकोऽग्निः भानुशशी भूमिसुतो बुधश्च गुरुश्च शुक्रस्य निराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातं भृगुर्वसिष्ठक्रतुरङ्गिराश्च मनुः पुलश्च पुलहश्च गौतमः रभ्यो मरीचिश्च वनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातं सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरिपिङ्गलौ च सप्तस्वराः सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातं सप्तार्णवाः सप्तकुलाचलाश्च सप्तर्षयो द्वीपवनानि सप्त भूरादिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभातं पृथ्वी सगन्धासरसास्तथापः स्पर्शी जवायुर्ज्वलनः स तेजः नभः सशब्दं महता सहैव कुर्वन्तु सर्वे